प्रथमप्रश्नः अस्ति कालिदासेन गीतिमयं खण्डकाव्यं विरचितं तत् किम् अस्ति? हनुमद्दूतं, पवनदूतं, मेघदूतं, हंसदूतं। ये खलु प्रायः सम्प्रति 10 जनाः उपस्थिताः सन्ति। ते अत्र चाट् बाक्स् मध्ये उत्तराणि लिखन्तु चेत् सम्यक् भवति। तेनापि अस्माकं ज्ञानं भवति। रोजालिन् महोदय नमस्कारः। सम्यक् एव। कालिदासेन विरचितं गीतिमयं खण्डकाव्यं तत् किं भवति? तद् भवति मेघदूतम् इति। अत्र सन्देहः नास्ति एव। मेघदूतम् इति भवति। गीतिकाव्यक्षेत्रे इत्युक्ते सन्देशकाव्यरूपेण काव्यत्रयम् इत्युक्ते पवनदूतं, मेघदूतं, हंसदूतम् एव प्रसिद्धं भवति एव। हनुमद्दूतमपि भवति, रामायणसन्दर्भे भवति। अतः एते एव किं भवन्ति? गीतिकाव्यस्य केचन उदाहरणानि सन्ति इति अपि वक्तुं शक्नुमः एव। कदाचित् प्रश्नः अपि आगच्छति, यथा मेघदूतम् अस्ति तथैव अन्य कानि काव्यानि सन्ति तद् भवन्ति हनुमद्दूतं, पवनदूतं, हंसदूतम् इति भवन्तः वक्तुम् अर्हन्ति एव। दूतकाव्यसम्पर्के एकं स्वतन्त्र वीडियो अपि मया निर्मितमस्ति। तद् कक्षा अनन्तरमेव तद् अहम् ऐ बटन् मध्ये स्थापयिष्यामि, तद् भवन्तः द्रष्टुम् अर्हन्ति। परवर्ती प्रश्नं पश्यन्तु। मेघदूतस्य कथायाः कः मूलस्रोतः? अत्र मेघदूतकाव्यस्य अथवा कथायाः मूलस्रोतः किम् अस्ति? ऐतिहासिकम् अथवा कविकल्पितः, जनश्रुति आधारितः अथवा एतेषु न किमपि? शारदा भारती बी इति बी सम्यक् एव। कवि स्वकीयमेव स्वयं यत् चिन्तितवान् तदेव सः अत्र उपस्थापयति। अतः सम्यक् विकल्पत्र किं भवति? कविकल्पित इति भवति। सः रामायणं पश्यति, दूतरूपेण गच्छति, तथैव सः अपि दूतरूपेण प्रेषयितुम् एवं विचिन्त्य सामाजिकरूपेण एव स्थापयति। अतः कथं किम् अस्ति? कविकल्पित अस्ति एव। परवर्ती प्रश्नं पश्यन्तु। मेघदूतस्य कथा क्षम्यतां, कालिदासस्य गीतिकाव्ये कस्य विरहव्यथा वर्णिता? अत्यन्तसरलः प्रश्नः एव। तृतीय प्रश्नः अस्ति। कालिदासस्य गीतिकाव्ये कस्य विरहव्यथा वर्णिता? विरहव्यथा इत्युक्ते विच्छेदकथा वर्णिता अस्ति। दक्षस्य, यक्षस्य, कुबेरस्य, कालिदासस्य। ये केपि समुपस्थिताः सन्ति वदन्तु। सम्यक् एव। अत्रापि विकल्पः समानः अस्ति एव। बी विकल्प एव अत्र सम्यक् भवति। यक्षस्य एव विरहगाथा अत्र किं भवति? वर्णितमस्ति। यक्षः एव स्वकीयपत्नीं यक्षिणीम् एव परित्यक्त्वा एव तत्र भवति शापकारणात्। कुत्र भवति? रामगिरिपर्वते। तं विषयमेव अत्र किं भवति? मुख्यरूपेण वर्णिता भवति एव। परवर्ती प्रश्नः पश्यन्तु। चतुर्थप्रश्नः अस्ति। मेघदूतस्य रचनासाहित्यस्य कस्मिन् विधायाः अन्तर्गतो भवति? किञ्चित् सामान्यप्रश्नं यदि अवगच्छन्ति चेत् उत्तरम् अत्यन्तसरलं भवति। यत् मेघदूत अस्ति रचना, तद् कस्य अन्तर्गतं भवति? गद्यकाव्यं, महाकाव्यं, गीतिकाव्यम् अथवा सगूक? गायत्री महोदय नमस्ते। सम्यक्। चतुर्थप्रश्नस्य उत्तरं सम्यक् एव अस्ति, गीतिकाव्यम् इति। एतद् भवति गीतिकाव्यं। केवलं गीतिकाव्यम् इति न, एतद् खण्डकाव्यम् इति उच्यते। पुनश्च केचन अपि दूतकाव्यम् अपि वदन्ति। अतः किम् एतत् सम्यक् विकल्पः भवति? गीतिकाव्यम् इति। गानं कर्तुं योग्यः। अस्तु। परवर्ती प्रश्नः अस्ति पञ्चमप्रश्नः। परन्तु मेघदूतं कीदृशं काव्यं? समानप्रश्नः एव अस्ति। मेघदूतं कीदृशं काव्यं? चम्पू, स्मार्त, गद्य, दूतः? वदामः अत्र सम्यक् उत्तरं किम् अस्ति? मेघदूतमेकं कीदृशं काव्यम् इत्युक्ते मेघदूतं भवति अस्माकं दूतकाव्यम् एकं। दूतरूपेण मेघम् एव प्रेषयति यक्षः, अतः मेघदूतं भवति दूतकाव्यमेव। कदाचित् प्रश्नः अपि भवति दूतकाव्यक्षेत्रे प्रथमं काव्यं किम् अस्ति इति। तत्रापि भवन्तः निसन्देहेन अपि चेतुम् अर्हन्ति। दूतकाव्यक्षेत्रे प्रथमं दूतकाव्यं भवति अस्माकं मेघदूतम् इति। परवर्ती समये किम् अनन्तरम् अन्ये अपि काव्यानि भवन्ति एव। किं लोकनाथ इति किं वदन्ति सर एबे सिलेबस कंप्लीट हे परिव पढ़ेल? हाँ निश्चयेन एव सिलेबस चिंता नास्ति, समाप्तं भविष्यति। आर्एस्ट विषये चिन्तयन्ति चेत् सिलेबस प्रायः निश्चयेन समाप्तं भवति एव। परवर्ती प्रश्नः अस्ति। मेघदूते कति श्लोकाः सन्ति? मेघदूते श्लोकानां संख्या का इति प्रश्नं कुर्वन्ति। 11+100, 75+100, 15+100 अथवा तद् भवति 63 इति। सम्यक् विकल्पत्र किं भवति एकवारं वदन्तु एव। मेघदूते श्लोकानां संख्या का अस्ति इति। मेघदूत इत्युक्ते सम्पूर्णमेघदूते, केवलं मेघ पूर्वमेघ इति विषये न पृच्छति एव। सम्यक् एव अत्र संख्या अस्ति एव 15+100 इति।
तत्र किं भवति 63 भवन्ति एव पूर्वमेघे, उत्तरमेघे भवति 52, आहत्य संख्या भवति एव अस्माकं 15 अधिक 100 इति। अतः सम्यक् विकल्पः अत्र एव तृतीयविकल्पः एव अस्ति एव। अस्तु, परवर्ती प्रश्नं प्रति गच्छामः। खण्डकाव्यं निम्नोक्ते विकल्पेषु कः एकः खण्डकाव्यं भवति? प्रायः सरलाः प्रश्नाः सन्ति, इत्यस्मात् कारणात् अहं भावयामि बहूनाम् उत्तरं सम्यक् भविष्यति इति। परवर्ती प्रश्नं पश्यन्तु। खण्डकाव्यम् एतेषु किं? दशकुमारचरितं, नलचम्पू, मेघदूतम् अथवा किरीटार्जुनीयम्? दशकुमारचरितं, नलचम्पू, मेघदूतम् अथवा किरीटार्जुनीयम्? पश्यामः चेत् अत्र सम्यक् विकल्पः किं भवति? सम्यक् एव सी विकल्पः एव अत्र सम्यक् भवति, किन्तु ततः पूर्वं वदन्तु यथा मेघदूतस्य रचनाकारः कालिदासः, तद्वदेव दशकुमारचरितस्य रचनाकारः कः अस्ति? एकवारं कामेण्ट् बाक्स् मध्ये वदन्तु। नलचम्पूः रचनाकारः कः अस्ति? एतदपि वदन्तु, यतोहि चम्पूकाव्यक्षेत्रे एतत् प्रथमं भवति एव नलचम्पू। पुनश्च किरीटार्जुनीयम् एतस्य रचनाकारः कः अस्ति अपि वदन्तु एव। सम्यक् एव दशकुमारचरितम् इत्यस्य रचनाकारः दण्डी इति। अग्रेपि वदन्तु नलचम्पूः रचनाकारः कः अस्ति इति, येन सम्यक् ज्ञानं भविष्यति एव। हाँ, सम्यक् अस्ति, किन्तु नलचम्पू उत्तरं न आगतम् एतावत्पर्यन्तम्। हाँ, तद् किरीटार्जुनीयं भारवी इति तु स्पष्टम् अस्ति एव। दण्डी अपि दशकुमारचरितम् इति स्पष्टमेव। हाँ, सम्यक् एव, त्रिविक्रमभट्ट एव नलचम्पू रचनाकारः, सम्यक् एव। एवं सामान्यरूपेण किञ्चित् चर्चां कृत्वा गच्छामः एव। परवर्ती अग्रे एव किञ्चित् विषयेषु अपि प्रवेशं कुर्मः, यथा दशकुमारचरित्रस्य अपि केचन प्रश्नान्, इत्युक्ते विषयवस्तुसन्दर्भे केचन प्रश्नान् अपि आलोचनां कुर्मः। मेघदूते कस्य छन्दस्य प्रयोगः भवति अथवा प्रयोगः अभवत्? स्तग्धरा, मन्दाक्रान्ता, हरिणी, शिखरिणी? सम्यक् एव अस्ति, मन्दाक्रान्ता। किञ्चित् सामान्यरूपेण अवगच्छन्तु। मन्दाक्रान्तछन्दे वर्णसङ्ख्या अस्ति 17। अत्र विरामः कुत्र कुत्र नेतव्यः? चतुर्थे, षष्ठे, सप्तमे, अत्र एव विरामः स्वीकरणीयं भवति। किन्तु पुनरेकवारं श्रावयामि, पदसङ्ख्या भवति एव 14, क्षम्यतां 17, चतुर्थे, षष्ठे, सप्तमे वर्णे किं भवति? अत्र विरामः नेतव्यः। इत्युक्ते प्रथमचतुर्थवर्णे, अनन्तरं पुनश्च षष्ठवर्णे, अनन्तरं सप्तमवर्णे एव। इत्युक्ते सप्तमे इत्युक्ते अन्तिमे इति चिन्तनीयमेव। तद्वदेव स्तग्धरा इति अस्ति। स्तग्धरा छन्दे किं भवति? अत्र 21 वर्णाः सन्ति। 21 मध्ये किं किं भवति? प्रति सप्तमे वर्णे एव अत्र स्वीकरणीयं भवति। विरामः कुत्र कुत्र इत्युक्ते सप्तमवर्णे एव विरामः नेतव्यः भवति एव। अस्तु, परवर्ती प्रश्नं प्रति गच्छामः। नवमः प्रश्नः अस्ति, किं पश्यन्तु। मेघदूतं संस्कृतसाहित्यस्य एकं नवीनकाव्यप्रकाशस्य उद्भावनायाः श्रेयं प्राप्यते, तत् केन नाम्ना विख्यातः? सन्देशः, खण्डकाव्यं, गीतिकाव्यम् अथवा स्तोत्रकाव्यं? प्रश्नम् अत्र करोति, यद् अस्माकं किम् अस्ति, मेघदूतम् अस्ति, तद् अस्माकम् एकं नवीनकाव्यस्य एव सद्भावनायाः श्रेयं प्राप्नोति, तद् केन नाम्ना प्रसिद्धं भवति? सन्देश, खण्ड, गीति, स्तोत्र? सम्यक् अस्ति एव। ये खलु ए इति विकल्पम् अत्र चयनं कुर्वन्ति, तेषाम् उत्तरं तु अत्र सम्यक् अस्ति एव, सन्देहः नास्ति। मेघदूतं किं करोति? सन्देशकाव्यरूपेण एव संस्कृतसाहित्यक्षेत्रे एव श्रेयं प्राप्नोति। यतः ततः पूर्वं खण्डकाव्यरूपेण कालिदासस्य मेघ किमस्ति? ऋतुसंहारः अस्ति। प्रथमं तस्य काव्यं ऋतुसंहारः किम् अस्ति? एकं खण्डकाव्यम् अस्ति। गीतिकाव्यमपि बहूनि सन्ति, किन्तु सन्देशकाव्यरूपेण एतत् प्रथमं भवति। अतः सम्यक् विकल्पः अत्र भवति सन्देशकाव्यम् इति। परवर्ती प्रश्नं पश्यन्तु। मेघदूतोपरि मल्लिनाथेन विरचिता टीका अस्ति, बहु प्रसिद्धा टीका अस्ति। अतः बहुत्रापि नाम एतस्मात् सन्दर्भात् अपि प्रश्नः आगच्छति, मल्लिनाथेन विरचिता टीका का इति। SSB मध्ये अपि प्रश्नः आसीत् समानरूपेण। सञ्जीवनी, नारायणी, दीपशिखा अथवा भामती? तत्र सम्यक् विकल्पः भवति सञ्जीवनी टीका। क्षम्यतां, मल्लिनाथेन विरचिता टीका भवति एव सञ्जीवनी टीका। एतत् किञ्चित् स्मरणे स्थापनीयमेव। परवर्ती प्रश्नं प्रति गच्छामः। मेघदूते कुबेरेण निर्वासितो यक्षः कुत्र वसतिं चक्रे? इत्युक्ते इतोपि एकः प्रश्नस्य अपि संशयस्य अपि समाधानं भवति। यथा यक्षः
कस्मात् इत्युक्ते श्रापग्रस्तः आसीत् इति कुबेरात् इति। कुबेरेण निर्वासित यक्षः कुत्र वसति इत्युक्ते सम्यक् अस्ति रामगिरि आश्रमे अलगापुर्याम् उज्जयिनी विशालायां। सम्यक् अत्र भवति किं रामगिरि आश्रमेषु। अत्र सम्यक् विकल्पः भवति रामगिरि आश्रमे एव स गत्वा एव निवासं करोति। अत्रापि स किञ्चित् स्पष्टं करोति रामगिरि आश्रमे इति किमर्थम् इति इण्टर्व्यू मध्ये प्रश्नं करोति। रामगिरि तु एकः पर्वतः अस्ति, स पर्वते किं तत्र आश्रमेषु इति किं तत्र किं वक्तव्यं भवति अस्माकं बहुत्र इण्टर्व्यू मध्ये पृच्छन्ति। तत्र इण्टर्व्यू मध्ये किम् उत्तरं वक्तव्यं यतोहि सः स्वयम् आश्रमं निर्माणं न करोति, वृक्षस्य अधः निवासं करोति अथवा पर्वतस्य यद् गुहा भवति तत्रापि सः निवासं करोति। अतः ते सर्वे आश्रमसदृशाः सन्ति। अतः पूर्वमेव तत्र केचन आश्रमं विनिर्म्य गतवन्तः एवमपि चिन्तयितुम् अर्हामः। अतः तत्र रामगिरि आश्रमेषु इति तत्र कथनं भवत्येव। अस्तु, परवर्ती प्रश्नं प्रति गच्छामः। नमस्कारः। अधस्तनवाक्यानां सत्यासत्यपर्यायेषु समीचीनं विचिन्तु। अच्छा, एतत् किञ्चित् क्रिटिकल् क्वश्चिन् अस्ति एव। मेघदूतम् इति एकं खण्डकाव्यं विद्यते अथवा मृच्छकटिकम् इति एतत् नाटकं वर्तते। मुद्राराक्षसः नाम प्रकरणम् अथवा मालतीमाधवौ ते कविप्रकरणं। समीचीनं किम् अस्ति इति पृच्छति। अनन्तरं चत्वारः विकल्पाः सन्ति। एतद् उक्तित्रयं भवति। अग्रे एव किम् अस्ति एतद् विकल्पचत्वारः अस्ति। अत्र किं भवति सत्यम् इति क इति कथनं सत्यमस्ति, ख अपि सत्यं, ग घ असत्यम् इति। बि विकल्प किम् अस्ति असत्यं, ख सत्यं, ग असत्यं, घ सत्यं। सी विकल्प किं वदति क सत्यम् अस्ति, ख सत्यम् अस्ति, प्रथमत्रयं सत्यं भवति किन्तु चतुर्थम् असत्यम् इति। डी मध्ये किं वदति प्रथम क घ सत्यं भवति किन्तु ख ग असत्यम् इति। एकवारं पुनः पश्यामः किं भवति इति। पश्यन्तु, अत्र मेघदूतम् इति एकं खण्डकाव्यं विद्यते, वाक्यं सत्यम् अस्ति, अत्र सन्देहः नास्ति। तथैव अन्तिमविकल्पः अपि पश्यन्तु, मालतीमाधवन् भवभूते कविप्रकरणम्। एतदपि किमस्ति एकं सत्यमस्ति, मालतीमाधवं भवभूते एव रचना अस्ति। अस्तु, अतः सम्यक् एतत् किं वक्तुं शक्नुमः एव, अत्र अन्तिमविकल्पः अत्र सम्यक् अस्ति इति। परवर्ती प्रश्नं पश्यन्तु। मेघदूतं प्रधानरसः, रससन्दर्भात् अपि प्रश्नाः भवन्ति। मेघदूतं प्रधानरसः शृङ्गारः, करुणः, वैराग्यः, शान्तः। वदामः अत्र सम्यक् उत्तरं किं भवति। सम्यक् एव, मेघदूतस्य प्रधानरसः किम् अस्ति, बहूनां यत् उत्तरमस्ति तदेव सम्यक् अस्ति, शृङ्गाररसः इति। मेघदूतस्य प्रधानरसः भवति शृङ्गाररसः इति। परवर्ती प्रश्नः समानरूपेण अस्ति एव। केवलं मन्दकान्ता छन्दसि निबद्धं किरतार्जुनीयं मेघदूतं बुद्धचरितं नैषधीयचरितं। पश्यामः चेत् तत्र सम्यक् विकल्पः किं भवति चतुर्दशप्रश्नस्य। केवलं मन्दाक्रान्ता छन्दसि रचितं काव्यम् अथवा निबद्धं भवति मेघदूतम् इति। परवर्ती प्रश्नं पश्यामः, पञ्चदशप्रश्नः। प्रायः 50 प्रश्नाः सन्ति, अतः किञ्चित् अधिकः कालः अपि गमिष्यति इति भावयामि अहं। मेघदूते प्रयुक्तः छन्दे प्रत्येकचरणे कति अक्षराणि सन्ति। अत्र छन्दसन्दर्भात् प्रश्नः आगच्छति। मेघदूते प्रत्येकछन्दे प्रयुक्तछन्दे प्रयुक्तछन्दे प्रत्येकचरणे अक्षराणां संख्या का अस्ति। 14, 15, 16, 17। अत्र पश्यामः चेत् सम्यक् उत्तरम् अत्र किं भवति। मेघदूते प्रयुक्तछन्दे प्रत्येकचरणे अक्षराणां संख्या अस्ति 17 इति। परवर्ती प्रश्नः अस्ति, पश्यन्तु। मेघदूतस्य अङ्गिरसः करुणविप्रलभः, संभोगशृङ्गारः अथवा वियोगशृङ्गारः। वदामः अत्र सम्यक् उत्तरं किं भवति। सम्यक् एव, अत्र शृङ्गाररसस्य एव प्रयोगः भवति। शृङ्गारेण सह अत्र कीदृशशृङ्गारः इत्युक्ते अत्र वियोगशृङ्गारः, विच्छेदशृङ्गारस्य एव अधिकाधिकप्रयोगः अस्ति एव। परवर्ती प्रश्नं पश्यामः। मेघदूतस्य कथावस्तु विभक्तः। मेघदूतस्य कथावस्तु केन विभक्तः भवति। खण्डेन, निश्वासेन, अध्यायेन अथवा सर्गेण। वदामः अत्र सम्यक् उत्तरं किं भवति। सम्यक् एव अस्ति, खण्डेन इति। बहूनाम् उत्तरं बहु शीघ्रमेव वदन्ति। मेघदूतस्य कथावस्तु विभक्तः भवति खण्डेन इति। उत्तरमेघ, पूर्वमेघ, उत्तरमेघ इति खण्डद्वयं तत्र भवति एव।
मेघदूतं कति भागेन विभक्तम्? अत्यन्तसरलः प्रश्नः अस्ति एव। 4 3 2 5 वदामः अत्र किं सम्यक् उत्तरं भवति? सम्यक् द्वयम् एव। अधिककालं न स्वीकरोमि, शीघ्रमेव चालयामः एव, यतोहि बहवः प्रायः प्रश्नसङ्ख्या या भवति तद्भवति 50 प्रश्नान् आलोचना करणीया अस्ति एव। मेघदूतस्य प्रमुखपात्रं यक्षः, कुबेरः, मेघः, यक्षिणी। वदामः अत्र सम्यक् उत्तरं किं भवति? मेघदूतस्य प्रमुखपात्रं, अत्र पश्यामः चेत् सर्वे एव के सन्ति इत्युक्ते प्रमुखपात्राणि सन्ति, किन्तु तेषु यदि कश्चन प्रमुखः भवति तर्हि सः भवति यक्षः इति। यक्षः एव किं भवति? मेघदूते एव किं भवति? प्रमुखपात्रं भवति। यक्ष नाम्ना एव मेघदूतस्य किं भवति? रचना भवति। यदि यक्षः न भवति चेत् कुबेरः न भवति, यक्षः न भवति मेघस्य आगमनं न भवति, यक्षिणी अपि आवश्यकी नास्ति। अतः सम्यक् उत्तरम् अत्र किं भवति? यक्षः इति। अस्तु, परवर्ती प्रश्नं प्रति गच्छामः। यक्षस्य स्वामी कः इति? कुबेरः, यमः, इन्द्रः, वरुणः। वदामः अत्र सम्यक् उत्तरं किम् अस्ति? यक्षस्य स्वामी एतेषु कः अस्ति? कुबेरः, जमः, इन्द्रः, वरुणः। सम्यक् अस्ति एव, बहूनाम् उत्तरम् अस्ति एव, कुबेरः इति। अत्र सम्यक् विकल्पः किं भवति? कुबेरः। यक्षस्य स्वामी कः भवति? कुबेरः भवति एव। परवर्ती प्रश्नं पश्यन्तु। मेघदूतस्य रचयिता कः? मेघदूतस्य एतेषु रचयिता कः? अत्यन्तसरलः प्रश्नः अस्ति, सन्देहः नास्ति एव। थम्बनेल् मध्ये वा आसीत् कालिदासः इति। इतोपि किञ्चित् अहं पृच्छामि प्रश्नान्। यथा मेघदूतस्य रचनाकारः कालिदासः, किन्तु कालिदासस्य कति कृतयः सन्ति? एकवारम् एतत् कामेण्ट् बाक्स् मध्ये वदन्तु। कालिदासस्य कृतीनां संख्या का अस्ति? पुनश्च भासस्य कृतीनां संख्या का भवति? 7। सम्यक्, कालिदासस्य कृतीनां संख्या 7 इति। भासस्य कृतीनां संख्या का भवति? अग्रे शीघ्रं किञ्चित् वदामः। भासस्य कृतीनां संख्या 13 नाटकानि एव। भासस्य 13 नाटकानि, येषु तद् विभागं भवति। भर्तृहरेः कृतिसंख्या का अस्ति? भर्तृहरि तु जानन्ति, भर्तृहरेः कृतिसंख्या का अस्ति? भर्तृहरि विषये इदानीं वदामः, शीघ्रं वदामः। भर्तृहरि 3 अस्तु, शतकत्रयम् इति कारणात् 3 इति वदन्ति, किन्तु तेन सह एकम् इतोपि ग्रन्थः अस्ति, वाक्यपद्यम् इति। तस्य शतकत्रयम् इति प्रसिद्धं भवति, तेन सह अपि वाक्यपद्यम् अपि एका कथा अपि तस्य भवति। अस्तु, परवर्ती समये दण्डेः कृतिसंख्या का भवति? अथवा दण्डेः कृतिसंख्या कति भवति? 3। सम्यक्। अस्तु, परवर्ती समये पश्यामः। मेघदूतं नास्ति, समानप्रश्नः अस्ति एव। किञ्चित् कन्फ्यूस्, पञ्च इति ये वदन्ति तेषां कथनस्य को अभिप्रायः अपि न ज्ञायते। दण्डिनः प्रबन्धत्रयम् इति प्रसिद्धम् अस्ति। अस्तु, पश्यन्तु। मेघदूतम् एकं नास्ति, गीतिकाव्यं भवति मेघदूतम्, एकं दूतकाव्यं मेघदूतं भवति, खण्डकाव्यमपि भवति। अतः अत्र सम्यक् विकल्पः किं भवति? एतदेकं गद्यकाव्यं नास्ति इति। मेघदूतस्य कथानकस्य उपजीव्यम् अस्ति। मेघदूत उपजीव्यम् इत्युक्ते कुतः गृहीतं भवति इति चिन्तयतु, अथवा मूलग्रन्थः कः? मेघदूतस्य यः कथा अस्ति सा कथा वास्तविकरूपेण कुतः गृहीतं भवति? पद्मपुराणं, ब्रह्मवैवर्तपुराणं, रामायणम् अथवा महाभारतम्, एवं 4 विकल्पाः सन्ति। मेघदूतस्य कथा अस्ति सा कथा कुतः गृहीतं भवति? पद्मपुराणं, ब्रह्मवैवर्तपुराणं, रामायणम् अथवा महाभारतम्। सम्यक्, अत्र गृहीतं भवति ब्रह्मवैवर्तपुराणात् एव किम् एतद् गृहीतं भवति एव। यथा किमर्थम् इत्युक्ते तत्र यद् नाम भवति यक्षस्य नाम, तदेव किं भवति? तत्र उल्लिखितं भवति एव। ब्रह्म यथा यक्षस्य नाम भवतु अथवा यक्षिणीयः नाम भवतु, तत्सर्वं तत्रैव उल्लिखितं भवति। एतस्मात् कारणात् बहूनां मतं भवति एतत् मेघदूतस्य कथा तु ततः गृहीतम् अस्ति इति। अस्तु, पुनरेकवारम् अस्ति समानप्रश्नः। मेघदूतस्य श्लोकसंख्या वर्तते 133, 110, 115, 112। सन्देहः नास्ति, अत्र 110 एव इत्युक्ते तृतीयविकल्पः एव शुद्धं भवति। 15,100 श्लोकः इति। मेघदूते उत्क्षिप्तश्लोकसंख्या वर्तते। मेघदूते उत्क्षिप्तश्लोकः कति सन्ति इति प्रश्नं करोति एव। 4, 5, 6, 7। पञ्चमप्रश्नं पश्यन्तु। पञ्चमप्रश्ने पृच्छति मेघदूते उत्क्षिप्तश्लोकसंख्या का अस्ति इति। एकवारं ये उत्तरं लिखन्ति ते
प्रश्न क्रमाङ्कं विलिख्य लिखन्तु। तेन किं भवति एव ज्ञायते एव किम् अस्ति सम्यक् किम् अशुद्धम् अथवा भवन्तः किं वदन्ति इति। सम्यक् एकवारं तत् स्पष्टं कुर्मः। यद् लिखामः तत्र प्रश्नसङ्ख्यासहितं लिखामः एव, तेन स्पष्टता आगच्छति एव। सम्यक् एव केवलं षड् पञ्च अथवा ए बि अनेन न ज्ञायते एव किं भवन्तः वदन्ति इति। सम्यक् एव मेघदूतस्य एव तद् उत्क्षिप्तश्लोकसङ्ख्या एव भवति षड् इति। परवर्ती प्रश्न मेघदूतस्य नायकः समानः प्रश्नः अस्ति। मेघः, वणिकः, राजा, जक्ष्यः। अत्र जक्ष्य एव भवति एव नायकः इति। भिलेन् इति कः पृच्छति चेत् तत्र भवन्तः वक्तुमर्हति कुबेरः इति, किन्तु भिलेन् इति न पृच्छति। अस्तु, यक्षस्य नाम किम् अस्ति? हेमामाली, वनमाली, हेमयक्ष अथवा विशालः। यक्षस्य नाम किम् अस्ति? सम्यक् एव अस्ति, सत्यं भवति। हेमामाली इति भवति यक्षस्य नाम। एतत् कुत्र उपलभ्यते? वास्तविकरूपेण सम्पूर्ण मेघदूते एतत् कुत्रापि लिखितं नास्ति यत् यक्षस्य नाम किमस्ति इति हेमामाली इति। एतत् ब्रह्मवैवर्तपुराणे एव उल्लिखितम् अस्ति। यतः तेन कारणेन बहूनां मतं भवति मेघदूतस्य उपजीव्यं भवति ब्रह्मवैवर्तपुराणे इति। अलकापुरीधीशः कः इति? कुबेरः, यक्षः, शिवः, मेघः। अलकापुरी अधीशः कः इति? अत्र सम्यक् उत्तरं भवति अलकापुरी अधीशः भवति यक्षः इति। क्षम्यतां, कुबेरः। अत्र सम्यक् विकल्पः किं भवति? कुबेरः इति। यक्ष इति मुखात् आगतम् एव। परवर्ती प्रश्नः अस्ति, यक्षस्य दूतः वर्तते। एतेषु यक्षस्य दूतः कः भवति? हंसः, पवनः, मेघः, गजः। सम्यक् अस्ति एव, 29 एव भवति मेघः। यक्षः मेघमेव दूतरूपेण प्रेषयति। परवर्ती प्रश्नं पश्यामः। तथैव हंसदूतः अपि भवति, पवनदूतः अपि अस्ति एव, अत्र सन्देहः नास्ति। दूतकाव्यानां सम्पर्के मया अपि एकं स्वतन्त्र वीडियो अपि निर्मितम् अस्ति, तदा भवन्तः द्रष्टुमपि अर्हन्ति एव। ये केपि एकवारं पश्यन्ति ते यदि वीडियो लैक् कुर्वन्ति उत्तमं भवति। यतोहि तु दर्शकानां संख्या प्रायः 30 अस्ति, किन्तु लैक् केवलं 17 जनाः सन्ति। यदि कुर्वन्ति चेत् उत्तमं भवति एव। अस्तु, परवर्ती प्रश्नं पश्यामः। मेघस्य यात्रा आरम्भस्थानं, मेघस्य यात्रा आरम्भस्थानं किम् अस्ति? अलकापुरी, कैलासगिरि, आम्रकूटपर्वत अथवा रामगिरि? एकवारं वदामः। मेघस्य यात्रायाः आरम्भस्थानं किम् अस्ति? रामगिरि इति भवति। यतोहि रामगिरि आश्रमे रामगिरिपर्वते एव किम् अस्ति? यक्षः निवासं करोति, अतः अत्र सम्यक् विकल्पः भवति रामगिरि इति। रामगिरिपर्वते एव तस्य निवासः अस्ति, अतः सम्यक् विकल्पः रामगिरि इति। परवर्ती प्रश्नं पश्यामः। 30, यक्षः कुत्र शापग्रस्तः सन् कालं स्थापयन्? यक्षः कुत्र शापग्रस्तः सन् कालम् अयापयत्? चन्द्रगिरि, रामगिरि, कैलासे? पश्यामः चेत् तत्र सम्यक् विकल्पः किं भवति? वदामः एकवारं। यक्षः कुत्र शापग्रस्तः सन् कालम् अयापयत्? रामगिरि। सम्यक् एव, अत्र सम्यक् विकल्पः भवति रामगिरिपर्वते एव। परवर्ती प्रश्नः अस्ति, पश्यन्तु। परवर्ती प्रश्ने वदति, यक्षस्य भर्ता इत्युक्ते पत्नी। यक्षस्य पत्नी का आसीत्? विशालाक्षी, महादेव अथवा कुबेरः? यक्षस्य पत्नी का आसीत्? क्षम्यतां, भर्ता इति अस्ति, स्वामी भवति। अहं पत्नी इति उक्तवान् एव, भार्या इति भवति एव, क्षम्यतां। तदा यक्षस्य भर्ता कः अस्ति? अत्र किञ्चित् शब्दः यते, अतः समस्या भवति। क्षणम् एकं। हरि ओम्। इदानीं शब्दः सम्यक् अस्ति। मेघदूत यक्षानुसार शापविमुक्ते कति मासः अवशिष्टः? यक्षस्य मेघदूत यक्षानुसारं शापविमुक्तिनिमित्तं कति मासः अवशिष्टः? प्रश्नं करोति एव। 5, 6, 4, 8 कति मासः अवशिष्टाः सन्ति इति। किञ्चित् बहितः एव ध्वनिः आगच्छन् आसीत्, अतः एका समस्या भवति स्म रेकार्डिङ्ग् समये। कति मासः अवशिष्टाः सन्ति इति।
सम्यक् एव चत्वारः मासाः अवशिष्टाः सन्ति। यापयति इति वदति, अवशिष्टचत्वारः मासाः सन्ति। विशेषणं नास्ति। एतेषु यख्यस्य विशेषणं किं नास्ति? शापेन अस्तगमितमहिमा अबलविप्रयुक्ता अश्लिष्टसानुः कनकवलयभंसरिक्तप्रकोष्ठः। वदामः अत्र सम्यक् उत्तरं किं भवति? एतत् सर्वे एव यख्यस्य कृते अस्ति। यथा शापेनास्तं गमितमहिमा एतद् भवति, तत्रैव अबलविप्रयुक्त इति यख्यस्य कृते एव अस्ति। शापेन युक्तः इति प्रथमवाक्यस्य उदाहरणमस्ति। अबलविप्रयुक्त इत्युक्ते पत्नी विरहयुक्ता इति यख्यस्य कृते अस्ति। कनकवलयभ्रंशरिक्तप्रकोष्ठः इति चतुर्थविकल्पः यद् अस्ति तदपि कस्य कृते अस्ति? यख्यस्य कृते अस्ति। द्वितीयश्लोके वदति स एतावत् दुर्बलः अभवत् येन कारणेन तस्य हस्तात् किं भवति, तद् यद् वलयः भवति तदेव अपतत् इति। अतः आश्लिष्टसानु इति कस्य कृते अस्ति? मेघस्य कृते अस्ति। अतः सम्यक् विकल्पः अत्र भवति ऑप्शन सी एव। यख्य कस्मिन् मासे मेघं ददर्श? यः यख्य आसीत् सः कदा मेघं पश्यति? श्रावणे, आषाढे, कार्तिके, माघे। वदामः अत्र सम्यक् उत्तरं किम् अस्ति? कदा सः पश्यति? यख्य कस्मिन् मासे मेघं पश्यति? श्रावणः, आषाढः, कार्तिकः, माघः। सम्यक् एव, आषाढस्य प्रथमदिवसे इति तद् वाक्यं भवति। अतः नैकेषु स्थानेषु कालिदासस्य एतद् गुणम् आधारीकृत्य आषाढस्य प्रथमदिवसे इति अपि जयन्ती अपि पालयन्ति। अतः यख्य कस्मिन् मासे मेघं ददर्श इत्युक्ते आषाढमासे पश्यति इति अत्र सम्यक् उत्तरं भवति। परवर्ती प्रश्नः अस्ति, कौतुकधानहेतुः कः? कौतुकधानहेतुः कः? हंसः, तडितः, जलदः, कुबलयः। वदामः अत्र 38 प्रश्नस्य सम्यक् उत्तरं किं भवति? कौतुकधानहेतुः कः? प्रायः किञ्चित् विलम्बेन सन्ति इति अहं भावयामि। बहूनाम् अत्र 38 प्रश्नं दर्शयामि, किन्तु 37 मध्ये एव सन्ति। कौतुकधानहेतुः कः? सम्यक् एव अस्ति। सम्यक्, कौतुकधानहेतुः कः भवति? वदामः एकवारम्। अत्र पुनः शब्दायते। राजराजसिति विशेषणं कस्य? मेघस्य, यख्यस्य, दिवाकरस्य अथवा कुबेरस्य? राजराजसिति पदस्य विशेषणं पदं किम् अस्ति? मेघ, यख्यस्य, दिवाकरस्य, कुबेरस्य? राजराजस्य, एकवारम् अत्र वदामः। राजराजस्य इति शब्दस्य कृते किं विशेषणं पदं भवति? क्षणम् एकं भवति। मध्ये मध्ये किं भवति, काचित् नेट्वर्क् समस्या भवति अथवा मध्ये यदा पौज् भवति तद् मध्ये तद् गच्छति एव इति चिन्तयामि अहम्। अस्तु, तदेकं वाक्यं प्रसिद्धम् अस्ति। राजराजस्य इति श्लोकसङ्ख्या विस्मरामि, तदेव सम्यक् उत्तरं भवति कुबेरस्य इति। राजराजस्य कोपेन एवं श्लोकं विस्मरामि। यदि कस्यचित् स्मरणे अस्ति चेत् वदामः एव। इतोपि 10 प्रश्नाः सन्ति, 40-50 पर्यन्तं। कण्ठाश्लेषः प्रणैतिः कः? कुबेरः, यख्यः, स्कन्धः, मेघः। कण्ठाश्लेषः कः भवति? कुबेरः, यख्यः, स्कन्धः, मेघः। सम्यक् एव, यख्य एव कण्ठाश्लेषः प्रणयिनी जने इति तत्र वदति एव इति तत्र वाक्यं प्रसिद्धम् अस्ति। कस्यचित् अस्ति विजयन्ती विजिता। महोदय किमस्ति 38 आन्सर् कोण? 38 प्रश्न एव किमस्ति एकवारं पश्यामः। कौतुकधानहेतुः कः? एतस्य उत्तरं मया पूर्वमेव उक्तमेव। अस्तु, एतस्य उत्तरं तु मया पूर्वमेव उक्तमेव। 40-50 मध्ये नेट्वर्क् समस्या भवति चेत् एवं मध्ये मध्ये कर्तनं भवति एव। अस्तु, प्रत्यासन्ने नभसि इत्यत्र कः मासः गृह्यते? नभसि इत्यत्र इत्युक्ते प्रत्यासन्ने नभसि दयित इति पूर्वं वाक्यं भवति। प्रत्यासन्ने नभसि इत्यत्र कः मासः गृह्यते? चैत्रः, श्रावणः, वैशाखः, आषाढः। वदामः अत्र सम्यक् उत्तरं किं भवति? श्रावणः।
नवस् इत्युक्ते श्रावणमासस्य विषये अत्र वदति एव। दयिता नाम किं? जननी भार्या विद्युद्दानम्। एते प्रश्नाः भवन्तः अपि यद् अस्माकं बर्नाली इति पुस्तकमस्ति तत्रापि उपलभ्यते, ततः अपि भवन्तः स्वीकर्तुमपि अर्हन्ति। तत्रापि प्रश्नाः सन्ति, तत्रापि द्रष्टुम् अर्हन्ति एव। दयिता नाम किं? परवर्ती प्रश्नः, दयिता नाम किं? जननी भार्या विद्युद्दानं। सम्यक् उत्तरम् अत्र भवति भार्या इति। मेघेन विद्यते ज्योति मरुत् सलिलं पृथिवी। पञ्चमश्लोकः अस्ति मेघदूतस्य। एकं तद् किम् अस्ति? धूम्रयोति सलिलमरुतं सन्निपातः मेघः इति तत्र वाक्यं भवति। तद् सम्पूर्णश्लोकं किं भवति? धूम्रयोति सलिलमरुतं सन्निपातक्व मेघः इति तदेव पूर्णं श्लोकं भवति। पञ्चमश्लोकः अस्ति एव। तत्र किं भवति? सन्निपात इत्युक्ते एकत्रिता भवति। धूम्रः ज्योतिः सलिलः मरुतः एतेषाम् एकत्रीकरणेन एव किं भवति? मेघस्य निर्माणं भवति। अतः सम्यक् उत्तरं किं भवति? ज्योति इति अस्ति, मरुतः इति अस्ति, सलिलम् इति अस्ति। मरुत इत्युक्ते तद् किं भवति? वायुः भवति। सलिलम् इत्युक्ते जलं भवति, किन्तु पृथिवी न भवति। अतः सम्यक् विकल्पः अस्ति पृथ्वी इति। परवर्ती प्रश्नं पश्यन्तु। चेतन अचेतनेषु प्रकृतिकृपणः के भवन्ति? बुभुक्षितः, मूढः, लोभिनः, कामार्ताः। मन्ये द्वितीयश्लोकः अस्ति इति अहं भावयामि। चेतन अचेतन मध्ये कः प्रभेदं द्रष्टुं न अर्हति? एकवारं वदामः अत्र सम्यक् विकल्पः किं भवति इति। अत्र सम्यक् विकल्पः किं भवति? कामार्थपुरुषाः। यः कामार्थपुरुषः भवति सः एव एतयोः मध्ये प्रभेदं द्रष्टुं न अर्हति। चेतन कुत्र अस्ति, अचेतन कुत्र अस्ति? अस्तु, 5 श्लोकः अस्ति, पञ्चमश्लोकः अस्ति। एतद् मन्ये चेतन अचेतनेषु मध्ये कः द्रष्टुं न अर्हति इति द्वितीयश्लोके अस्ति इति अहं भावयामि। एतदेकवारं चिन्तनीयमस्ति, ममापि स्मरणे नास्ति कुत्र अस्ति इति। मेघः केषां वंशे जातः? मेघस्य वंशः किमस्ति? सुराणां, पुष्करावर्तकानां, गन्धर्वाणां, किन्नराणां। सम्यक् अस्ति। मेघः केषां वंशे जातः इत्युक्ते पुष्करावर्तकानां वंशे मेघः जातः इत्येव स्पष्टमस्ति एव। स्पष्टं किं भवति? मेघः केषां वंशे जातः? पुष्करावर्तकानां वंशे मेघः जातः एव। किन्नराणां निवासस्थानं कुत्र अस्ति? एतस्य उत्तरमपि भवन्तः वक्तुम् अर्हन्ति। तद् यदि भवन्तः अभिज्ञानशाकुन्तलं पश्यन्ति, अभिज्ञानशाकुन्तले एतद् उल्लिखितम् अस्ति। किन्नराणां निवासस्थानं कुत्र अस्ति? एकवारं भवन्तः वदन्तु किन्नराणां कृते कः पर्वतः रूपेण अस्ति इति। सम्यक् रूपेण वदन्तु। किन्नराणां कृते एकः पर्वतः अत्र उल्लिखितः अस्ति। कः पर्वतः सः इति? किञ्चित् ममपि विस्मरणं भवति, अहमपि किञ्चित् चिन्तयामि, एकवारं पश्यामः एव। किन्नराणां निवासः तत्र किम् अस्ति? एकं किं पुरुषः? हेमकूटपर्वत इति एतत् स्मरणे स्थापयन्तु। किन्नराणां निवासस्थानं कुत्र इति कदाचित् प्रश्नः आगच्छति चेत् अभिज्ञानशाकुन्तले एव 7म् अङ्के स्पष्टरूपेण उल्लिखितः अस्ति। तत् पर्वतस्य नाम स्थापयन्तु। तत्र मरीचेः अपि आश्रमः अपि आसीत्। पर्वतस्य नाम भवति एव किं नाम? हेमकूटपर्वत इति। किन्नराणां निवासस्थानं किम् अस्ति? हेमकूटपर्वत इति। 7म् अङ्के यदा किं तद् स्वर्गात् दुष्यन्तस्य प्रत्यावर्तनं भवति, तस्मिन् समये सः हेमकूटपर्वतं पश्यति, अनन्तरं तत्र मारीचेः आशीर्वादं ग्रहीतुं गच्छति एव। अस्तु, परवर्ती प्रश्नं प्रति गच्छामः। किञ्चित् विषयः तु भिन्नं भवति। मेघः कस्य प्रकृतिपुरुषः अस्ति? भानोः, विष्णुः, मघोनः, गगनस्य। वदामः अत्र स्पष्टम् उत्तरं किम् अस्ति? 47 प्रश्नसङ्ख्या। मेघः कस्य प्रकृतिपुरुषः अस्ति? भानुः, विष्णुः, मघोनः, गगनस्य। ये केपि सन्ति उत्तरं वदामः अत्र सम्यक् किम् अस्ति इति। सम्यक् एव अस्ति, मघोनः इति एव सम्यक् उत्तरं भवति। लब्धकामा यात्रा कस्मिन् वरं न? अधमे, अधिगुणे, कर्मणि, मित्रे।
हाँ वदामः अत्र सम्यक् उत्तरं किं लब्धकामे यत्र कस्मिन् वरं न अधमे अधिगुणे कर्मणि मित्रे वदामः अग्रे मध्ये मध्ये अपि दूरवाणी अपि आगच्छति लब्धकामे यत्र कस्मिन् वरं न सम्यक् अस्ति एव वरम् अधिगुणे श्लोकः प्रसिद्धम् अस्ति एव किं तद् विस्मरामि मम अपि लब्धकामा वरम् अधिगुणे किं न स्मरामि एव अस्तु अस्तु परवर्ती समये पश्यामः एव बाह्योद्यान शिरश्चन्द्रहरशिर चन्द्रिकाधीत वर्तते बाह्योद्यानस्थितहरशिर चन्द्रिका अधीत वर्तते अत्र कस्य विषये उल्लिखितः अस्ति षष्ठश्लोकः वा अस्तु वीरेव पक्षिणी अलका बाह्योद्यानस्थितहरशिर चरचन्दिका अधीतः एतद् भवति एव अलका विषये एव वर्णनं भवति अलका यद् स्थानम् अस्ति तत्र किं भवति बाह्ये एव अलकानगर्याः बहिः एव एकम् उद्यानम् अस्ति तत्सर्वम् अत्र एव वर्णितम् अस्ति एव अन्तिमप्रश्नः अस्ति यक्षेश्वराणां वसतिः वर्तते यक्षेश्वराणि यक्षाः सन्ति तेषां वसति कुत्र अस्ति इति प्रश्नं करोति एव कैलासः रामगिरि हिमालय अलका वदामः अन्तिमप्रश्नः किमस्ति अलकापुरी एव अलकापुरी भवति यक्षाणामेव निवासस्थलः इति 50 प्रश्नाः आसन् प्रायः पूर्वमेव सन्दर्भे एव एते प्रश्नाः आसन् आशा करोमि भवन्तः सम्यक् रूपेण भागं गृहीतवन्तः इति यदि सम्यक् आसन् प्रश्नाः सरलाः आसन् त्रिस्वकीयमित्रैः साकम् अपि भवन्तः लिङ्क् आदिकं शेर् कर्तुम् अर्हन्ति विरमामि मित्राणि पुनः अग्रे मिलामः तावत्पर्यन्तं जयतु भारतं वदतु संस्कृतं वन्दे मातरं धन्यवादः शुभरात्रि यदि किमपि प्रष्टुम् इच्छन्ति चेत् पृच्छन्तु एव अत्र निमेषद्वयमेव धन्यवादः यदि किमपि सन्देहः अस्ति पृच्छामः एव किमपि अस्ति वा सन्देहः संशयः किमपि प्रष्टुम् इच्छन्ति चेत् अत्र अन्यथा अत्र चाट् बाक्स् मध्ये लिखन्तु अग्रिमसत्रे तान् विषयान् वयं चर्चां कुर्मः एव अस्तु शुभरात्रिः